नमो नमः। अहं पार्थः। अहं वित्तकोशाधिकारी। अहं प्रभाते 6:00 उत्तिष्ठामि। सार्धषड्वादनपर्यन्तं दन्तधावनं तथा स्नानं करोमि। 6:30तः सपादसप्तवादनपर्यन्तम् अहं व्यायामं करोमि। अनन्तरम् अहं प्रातराशं खादामि। 8:00 अहं कार्यालयं गच्छामि। तत्र अहं 9:00तः 1:00पर्यन्तं कार्यं करोमि। मध्याह्ने 1:00 अहं भोजनं करोमि। पुनः 1:30तः सायङ्काले 6:00पर्यन्तं कार्यं करोमि। मध्ये चायं पिबामि। अनन्तरं 7:00 गृहम् आगच्छामि। 8:30 भोजनं करोमि। तदनन्तरं दूरदर्शनं पश्यामि। रात्रौ कञ्चित् कालं पुस्तकमपि पठामि। अपि च 11:00 निद्रां करोमि। धन्यवादाः।